तर्हि गृहकार्यं किम्? लोकोक्तीनां कंठस्थीकरणं, सन्धीनाम् अभ्यासः, इदं शब्दः पुनः अदस् शब्दस्य कंठस्थीकरणं, तेन सह पूर्वपठितानामपि शब्दानां धातुरूपाणां च कंठस्थीकरणं कर्तव्यम्। इदानीं प्रायः सर्वेपि असेस्मेंट इंटरमीडिएट असेस्मेंट स्वीकृतवन्तः इति मन्ये। तत्र कोऽपि संशयः अथवा कति जनाः स्वीकृतवन्तः? हस्तम् उन्नयन्तु। केचन प्रथम अटेम्प्ट प्रथमवारमेव सम्यक् लिखितवन्तः। सम्यक्, अस्तु। 35 जनाः स्वीकृतवन्तः सन्ति। उत्तमम्। अस्तु, तत्र प्रश्नः कोऽपि अस्ति वा? अस्ति चेत् तत्र क्वेश्चन एंड आंसर इत्यत्र स्थापयन्तु। पश्यामि। अस्तु, यान्तावान्तदेशसन्देह अभ्यासः न, तद् भवन्तः किञ्चित् अन्विष्यन्तु इति अहं न दत्तवती अत्र। अमित महोदय किं सम्यक् नावगतम्? एग्जाम्पल ऑफ पारै वा परै वा किं न ज्ञातम्? आम्, तत्र केवलम् उकारस्य स्थाने शम्भु आगच्छताम् इत्यत्र केवलम् उकारस्य स्थाने व आदेशः भवति। अतः अग्रिमपदं तथैव भवति, उत्तरपदं समानं भवति। शम्भागच्छताम् इति भवति। तत्र प्रश्ने विना इति किञ्चित् आसीत्। प्रायः वायु इति आवरणे दत्तम् इति मन्ये। पूर्वं निर्देशः आसीत्, इन्स्ट्रक्शन किम् आसीत्? क्वचित् मल्टिपल करेक्ट आंसर्स भवन्ति। तत्र यदि उभयम् अथवा द्वयम्, if there is two correct answers, you have to choose both also, then only you will get marks. प्रायः विना इत्यत्र वायुम् अथवा वायुना इति यत्किमपि एकं चितं स्यात्, अतः तत्र अंकः न प्राप्तः इति मन्ये। पर्यायपदानि कष्टम् आसीत् वा? यत्र यद्यद् आसीत् पाठ्यक्रमे तदेव दत्तं खलु मया, अतः अमरकोशः द्रष्टव्यः इति उक्तं मया। आम्, भवति प्लस अधुना, भवत्यधुना। सम्यक् सम्यक् अरुण महोदय। आम् भगिनी, आगच्छताम् इति द्विवचनम्, अतः शम्भु इति द्विवचनं स्वीकृतम्। आम्, बालकाय जम्बूफलानि रोचते। सम्यक्। यदा रोचते अथवा दा धातुः ददाति इति भवति, तदानीं कर्ता सर्वदा चतुर्थी विभक्तौ भवति। बालकाय फलं रोचते, बालकाय मधुरं रोचते, बालकाय फलं ददामि। यत्र यत्र रोचते पुनः ददाति इति क्रियापदं भवति, तत्र सर्वत्र कर्ता चतुर्थी विभक्तौ भवति।
आम् विना इति यत्र यत्र भवति तत्र द्वितीया तृतीया पञ्चमी विभक्तिः भवति। यदि अत्र असेस्मेंट मध्ये न्यूनाः अंकाः प्राप्ताः चेत् खेदः मास्तु, एषः अभ्यासार्थम् अस्ति। यदि वयं दोषान् कुर्मः चेतेव अग्रे सम्यक् उत्तमं कर्तुं शक्नुमः। अतः कदाचित् दोषाः अपि करणीयाः भवन्ति, परन्तु अनवधानेन दोषाः क्रियन्ते चेत् तत्र क्लेशः नास्ति। ज्ञात्वापि दोषाः क्रियते चेत् ते न गण्याः। अस्तु, अन्यः कोऽपि प्रश्नः अस्ति वा? न 50 प्रश्नाः एव आसन्। महाराज्ञी इति शब्दः, तत्र गौरी शब्दं भवन्तः जानन्ति। गौरी शब्दस्य गौर्यै इति भवति। अतः महाराज्ञै इत्यत्र यकारः न भवति, ऐकारः, ज्ञ इत्यस्य ऐकारः भवति। ज्ञ य ऐ इति उत्तरं साधु न। चंद्रकला भगिनी, यदि केपि असेसमेंट न स्वीकृतवन्तः चेत् एनी टाइम यू कैन एक्सेस दैट। There is no time limit. This intermediate assessment for your practice only. Now today also you can take the assessment. There is no time limit. Maharajnyai. तत्र एकं विजातीय पदं चिनुत इति प्रश्नः आसीत्। तारणः, सोमः, इतोपि द्वयं ऑप्शन आसीत्। तत्र सोमः इति उत्तरं। किमर्थं? तत्र संवत्सरेषु सौम्यः इति संवत्सरः अस्ति, न तु सोमः। अतः सोम इज द विजातीय पदम्, ऑड वर्ड। सी पुनः ओशन द्वयमपि समानं न वा? सागरस्य कृते एव उच्यते खलु। चंद्रकला भगिनी, भवत्याः in your dashboard only notification will come. Otherwise you go to exams, there intermediate SSS Dvitiya intermediate assessment will be there, and you click on attempt. Later you have to tick there and you can take the assessment. चित्रभानु इति आसीत् वा? वस्तुतः पठितम् अस्माभिः, सूर्यस्य अपि पर्यायपदं संवत्सरस्य अपि। प्रश्ने आसीत् वा?
अस्तु। चंद्ररेखा भगिनी, हरि ओम्। तत्र पूर्वं भवन्तः पठितवन्तः त्वा प्रत्ययः तुमुन् प्रत्ययः इति महोदयेन किञ्चित् पाठितं। तत्र किञ्चित् अहं पुनरावर्तनं कारयितुम् इच्छामि। नमस्ते भगिनी। या नमस्ते भगिनी। चित्रभानु स्वभानुश्च तारणः पार्थिवो व्ययः। We have learned that. So Chitrabhanu was in Samvatsara. I did not mark that. I lost 1 mark for that. It is also sun, no? आम्, परन्तु प्रश्नः कथम् आसीत् तत्र? पर्यायवाची पदानि लिख। अन्यानि कानि कानि आसन्? अन्यानि सविता आसन्, रवि, रविः and Chitrabhanu. So when I did not mark Chitrabhanu, I lost 1 mark. I marked Savita also, Ravi, and then another mark went in Sagar and Samudra. I marked only Samudra, so I lost 1 mark there. Because ocean means Arnava and other things. I don't know, there's no difference between Sagar and ocean and sea in Sanskrit. क्लेशः नास्ति भगिनी, क्लेशः नास्ति। So okay, I will learn from my mistake. परन्तु कदाचित् प्रश्नाः कथं भवन्ति इत्यपि एकवारम् अवधानं दातव्यं भवति। इदानीं पूर्वं भगिनी, तत्र पूर्वं क्षणमेकम्, आम्, पूर्वं वयं श्रूयते वा? Yes, I can hear. आम्, त्वा तुमुन् प्रत्ययं पठितवन्तः। तत्र अहं केवलं पठति इति वदामि चेत् त्वा प्रत्ययस्य रूपं कथं भवति इति वक्तव्यं। पठति पठित्वा, लिखति लिखित्वा, एवं। मिलति मिलित्वा, भवति मिलित्वा, मिलित्वा, आम्, भवति भूत्वा, सम्यक्। प्रक्षालयति, प्रक्षालयित्वा, प्रक्षालयित्वा, सम्यक्। क्रीडति, क्रीडित्वा, क्रीडित्वा, सम्यक् भगिनी, धन्यवादः। धन्यवाद। तत्र प्रायः यत्र पर्यायपदानि इति भगिन्या उक्तं, तत्र प्रश्नः तु भास्करः, चित्रभानुः, सविता, निशाकरः इति किम् आप्शन्स् आसन्। अतः निशाकरः इति तु सूर्यस्य पर्यायपदं न, अन्यानि 3 अपि सूर्यस्य पर्यायपदानि, अतः अन्यानि 3 अपि चेतव्यानि भवति। अग्रे चंद्रु महोदय। नमस्कारः भगिनी, राम राम। राम राम राम। अहं क्रियापदं वदामि, तस्य तुमुन् रूपं कथं भवति इति वदतु। गच्छति, गन्तुम्, आगच्छति, आगन्तुम्, आगन्तुं, सम्यक्। क्रीडति, क्रीतुम्, क्रीडितुं, क्रीडितुम्, सम्यक्।
भवति आक्तुं भवितुं भवितुम् आम् सम्यक् लिखति लेखितुं किं लेखितुं लेखितुं सम्यक् खादति coming out खादितुं खादितुम् आम् आम् आम्। खादितुं सम्यक् धन्यवादः महोदय धन्यवादः भगिनि अग्रे समर्थ महोदय समर्थ महोदय अस्ति वा महोदय भवतः ध्वनिः न श्रूयते नमस्ते हरि ओम दीपन महोदय भगिनी हाँ क्रियापदं वदामि तस्य त्वा प्रत्ययस्य रूपं वदतु धावति धावत्यः त्वा प्रत्ययः पठति पठित्वा धावति धावित्वा सम्यक् लिखति लिखित्वा सम्यक् शृणोति शृणुत्वा श्रुत्वा श्रुत्वा इति भवति करोति कृत्वा कृत्वा सम्यक् धन्यवादः धन्यवादः भगिनी अत्र त्वा इत्यादि रूपाणि कथं भवन्ति इति प्रायः संशयः भवेत् प्रत्ययाः सर्वदा धातोः कृते भवन्ति उदाहरणार्थं कृ धातुः इति अस्ति करोति इत्यस्य कृ धातुः कृ धातोः त्वा प्रत्ययः भवति चेत् तत्र त्वा इत्यत्र ककारः लोपः भवति केवलं कृ पुनः त्वा इति अवशिष्यते तदानीं कृत्वा इति रूपं भवति पुनः जानाति इत्यस्य ज्ञा धातुः ज्ञा धातोः त्वा प्रत्ययः भवति चेत् ज्ञात्वा दा धातोः ददाति दा धातोः त्वा प्रत्ययः भवति चेत् दत्वा परन्तु पठित्वा गत्वा लिखित्वा इत्यादीनां किमर्थम् इकारः इति प्रश्नः भवेत् पठित्वा पठ इति केवलं धातुः इकारः कुतः इति चेत् तत्र अन्यत् सूत्रं भवति अतः पठित्वा इति इकारः श्रूयते पठित्वा गत्वा इत्यत्र केवलं गम धातोः मकारः लोपः भवति गत्वा इति भवति क्रीडित्वा पीत्वा इति पा धातुः पिबति इत्यस्य पीत्वा इति भवति एतद्विषये इतोपि अग्रिमकक्षायां चर्चां कुर्मः सम्पूर्णम् अस्तु प्रश्नपत्रम् एकवारं द्रष्टव्यं वा एकक्षणम्
अस्तु प्रायः प्रश्नानाम् उत्तरे तत्र क्लेशः न स्यात् इति मन्ये यतोहि पाठात् एव प्रश्नाः मया स्वीकृताः तत्र क्लेशः नास्ति इति मन्ये अग्रे उत्तराणि उक्त्वा गच्छामि परमेश्वरस्य द्वे नेत्रे स्तः तौ सूर्यचन्द्रौ न तु सूर्यनक्षत्रे भूमिचन्द्रौ इत्यादि न सूर्यचन्द्रौ उत्तरम् कस्य षोडशकलाः सन्ति चन्द्रस्य षोडशकलाः घृतेन किं वर्धते बुद्धिः वर्धते इति पाठे एव अस्ति गावः लोकस्य मातरः दशरथस्य वंशः सूर्यवंशः वसिष्ठः कुलगुरुः आसीत् न तु अमात्यः सेनाधिपतिः न तु राजा कीदृशानि वाक्यानि स्मर इति मन्त्री वदति उपनिषद्वाक्यानि स्मर इति वदति चन्द्रः कां परितः प्रदक्षिणं करोति भूमिं परितः पञ्चगव्ये किं नास्ति पाठ्येपि अभ्यासेपि समानः प्रश्नः अस्ति नवनीतम् इति पञ्चगव्ये नास्ति कः सीताम् अपाहरत् रावणः सीताम् अपाहरत् डैश एषः गुरोः उपदेशः न तत्र धर्मं चर स्वाध्यायात् मा प्रमदः अतिथिदेवो भव एतानि उपदेशवाक्यानि आसन् सत्यं मा वद इति उपदेशः न केवलं सत्यं वद इति उपदेशः आसीत् पुनः श्लोकं भवन्तः जानन्ति पूरितवन्तः प्रायः सर्वेपि प्रथमस्य अगजानन पद्मार्कम् इत्यत्र एकदन्तम् उपास्महे परिधावी प्रमादी च आनन्दो राक्षसो नलः अग्रे रघुनाथाय नाथाय सीतायाः पतये नमः डैश सन्निधिं सन्निधिं क्रियात् सर्वदा सर्वदास्माकम् इति उत्तरम् सूर्यः इत्यत्र पर्यायपदानि चिनुत अत्र पर्यायपदत्रयं समीचीनम् उत्तरं करेक्ट आन्सर्स 3 there are 3 correct answers if you have tick only 2 then you don't get the marks you have to tick all the correct answers so bhaskarah chitrabhanuh savita these are the correct answers nishakarah this is not paryaya pada for surya this is the paryaya pada for chandra so this is wrong answer sutah tanayah atmajah sunuh these are the correct answers putri this is wrong sagarah arnavah jaladhihi samudrah correct answer kamalam wrong prasuhu janani mata janayitri agraja wrong answer ratrihi kshapa kshanada nishithini these are the correct answers diva ityukte daytime अतः रात्रिः इत्यस्य उत्तराणि क्षपा क्षणदा निशीथिनी चन्द्रः विधुः ओषधीशः कुमुदबान्धवः these are in the अमरः whatever we learned in Amara there you can find these names aharpatihi this is a paryayapada for surya so aharpatihi is the wrong answer next dash paritah भ्रमराः भवन्ति परितः इति अस्ति अतः पुष्पशब्दस्य द्वितीया विभक्तिः पुष्पं परितः अनन्तरं डैश उभयतः वृक्षौ स्तः उभयतः परितः अभितः इत्यादि शब्दाः यदा भवन्ति तदानीं द्वितीया विभक्तिः भवति अतः शालां परितः न तु शालायाः और शालायां युवकः डैश कार्यं करोति हस्त is in the bracket so hastena or hastabhyam कार्यं करोति next dash vina जीवनं दुष्करं वायु is in the bracket so
Vayum vina, vayuna vina. Both are the correct answers. Vayum and vayuna. Shambhave namaha, Maharajnyai namaha. Adityah मित्रेण सह पठति. सह इति अस्ति, अतः तृतीया विभक्तिः मित्रेण. अग्रे डैश नमः, माता इति आवरणे अस्ति. मातृशब्दस्य चतुर्थी विभक्तिः मात्रे, न तु माताय अथवा मातायै इति न भवति. मात्रे नमः. प्रायः शब्दरूपाणि जानन्ति. हरिः हरि इति दीर्घः. हरि हरयः. धेन्वां धेनौ इति रूपद्वयमस्ति. धेन्वां धेनौ, धेन्वोः धेनुषु. मातरं मातरौ, मातृः. मातॄन् इति न भवति. तत्र पितृशब्दे पितॄन् इति भवति. मातृशब्दे मातृः इति बहुवचनम्. अग्रिमं कृष्णे कृष्णयोः कृष्णेषु. तत्र नकारः अथवा कदाचित् कृष्णौ हरौ इति भ्रमः भवेत्. अतः कृष्णौ कृष्णे इत्येव, न तु कृष्णौ. गोः गौः किम् अस्ति? गोः गवोः गवां. गोः इति षष्ठी विभक्तिः. गोः इति षष्ठी विभक्तिः. अतः गोः गवोः. अपठत् अपठताम् इति द्विवचनं. पुनः प्राप्यै. प्राप्ये इति चेत् दोषः. प्राप्यै, प्राप्ये प्राप्यावहे प्राप्यामहे. प्राप्ये इति शुद्धं, प्राप्ये इति दोषः. अग्रे पिब पिबतात् पिबतम् इत्येव. पिबथं महाप्राणः अस्ति चेत् दोषः. ददाति दत्तः ददति इति शुद्धं. ददति इति शुद्धं. ददन्ति इति अस्ति चेत् दोषः. अभ्यासेऽपि मया कारितं. ददति इति शुद्धं. विद्यते विद्येते विद्यन्ते, विद्यसे इति शुद्धम्. अस्मि स्वः स्मः. केवलं विसर्गरहितं स्म चितं चेत् दोषः. अस्मि इति लट्लकारः अस्ति. अतः पालयानि पालयाव पालयाम. पालयाव इति लोट्लकारः. पालयावः इति विसर्ग सहितः कृतः चेत् दोषः. पुनश्च अस्य विरुद्धार्थकपदं चिनुता. अपोजिट् वर्ड्. दोषः गुणः. वामः दक्षिणः. गच्छतु आगच्छतु. न्यूनम् अधिकम् अन्तिकं दूरम्. अन्तिकम् इत्युक्ते समीपम् इति अर्थः. विजातीयपदं चिनुता. तारणः व्ययः सोमः विकारी. अत्र सोमः इति संवत्सरः न, सौम्यः इति संवत्सरः अस्ति. अतः सोमः इस् द ऑड वर्ड. अग्रे प्रभवः दधि नवनीतं घृतं. प्रभवः इस् द आंसर बिकॉज all these are the dairy products. इत्युक्ते क्षीरात् उत्पन्नानि एतानि. दधि नवनीतं घृतं. प्रभवः संवत्सरः. अग्रे अलिखत् वद दण्डय आचरतात्. अलिखत् is the answer because alikhat is lang lakara and other three are लोट लकार रूपाणि. वद दण्डय आचरतात्. अग्रे कलत्रं जाया पत्नी भार्या. एतद् मया सूचितम् आसीत्. एवमपि प्रश्नाः भवितुम् अर्हाः इति. कलत्रम् इति एकं नपुंसकलिङ्गशब्दः. अन्ये स्त्रीलिङ्गशब्दाः. अतः कलत्रम् इस् द आन्सर्.
अन्तिकं दूरम् उक्तं मया। वामः दक्षिणः, वामः इत्युक्ते लेफ्ट, दक्षिणः राइट, अतः उत्तरः इत्यादिकं न भवति। प्रायः अशोक महोदय अवगतम् इति मन्ये, वामः दक्षिणः। तत्र प्रश्ने अपि आसीत्, भवताम् अभ्यासे अपि आसीत्। अस्तु, इतोपि ये न स्वीकृतवन्तः ते अपि स्वीकर्तुं शक्नुवन्ति। यदा कदापि भवन्तः टेस्ट स्वीकर्तुं शक्नुवन्ति, असेस्मेंट स्वीकर्तुं शक्नुवन्ति, क्लेशः नास्ति। देयर इज नो टाइम लिमिट फॉर द इंटरमीडिएट असेसमेंट। अस्तु, समापयामः। सर्वेषां कृते धन्यवादाः। राम राम राम।